अथातः शोधनादिगणसङ्ग्रहमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः मदनमधुकलम्बानिम्बबिम्बी विशालात्रपुसकुटजमूर्वादेवदालीकृमिघ्नम् विदुलदहनचित्राः कोशवत्यौकरञ्जः कणलवणवचैलासर्षपाश्छर्दनानि निकुम्भकुम्भत्रिफलागवाक्षी सृक्षङ्खिनी नीलिनितिल्वकानि शम्याककम्पिल्लकहेमदुग्धा दुग्धं च मूत्रं च विरेचनानि मदनकुटजकुष्ठदेवदाली मधुकवचादशमूलदारुरास्नाः यवमिषिकृतवेधनङ्कुलत्था मधुलवनं त्रिवृता निरूहणानि वेल्लापामार्गव्योषदार्वीसुरालाबीजं शैरेशं बार्हतं शैग्रवं च सारो माधूकसैन्धवन्तर्क्षशैलं त्रुट्यौ पृथ्वीकाशोधयन्त्युत्तमाङ्गम् भद्रदारुनतङ्कुष्ठं दशमूलं बलाद्वयम् वायुं वीरतरादिश्च विदार्यादिश्च नाशयेत् दूर्वानन्तानिम्बवासात्मगुप्ता गुन्द्राभीरुष्शीतपाकी प्रियङ्गुः न्यग्रोधादिः पद्मकादिस्थिरे द्वे पद्मं वन्यं सारिवादिश्च पित्तम् आरग्वधादिरर्कादिर्मुष्ककाद्योसनादिकः सुरसादिः समुस्तादिर्वत्सकादिर्बलासजित् जीवन्ति काकोल्यौ मेदे द्वे मुद्गमाशपर्ण्यौ च रूषभकजीवकमधुकञ्चेति गणो जीवनीयाख्यः विदारिपञ्चाङ्गुलवृश्चिकालीवृश्चीवदेवाह्वयशूर्पपर्ण्यः कण्डूकरी जीवनह्रस्वसंज्ञे द्वे पञ्चके गोपसुता त्रिपादी विदार्यादिरयं हृद्यो ब्रूह्मणो वातपित्तः शोषगुल्माङ्गमर्दोर्ध्वश्वासकासहरो गणः सारिवो क्षीरकाश्मर्यमधूकशिशिरद्वयम् यष्टीपरूषकं हन्ति दाहपित्तास्रतृज्वरान् पद्मकपुण्ड्रौ वृद्धितु गर्धः शृङ्ग्यमृतादशजीवनसंज्ञाः तन्यकराघ्नन्तीरणपित्तं प्रीणनजीवनबृंहणवृष्याः परूषकं वराद्राक्षाकट्फलं कतकात्फलम् राजान्दाडिमं शाकं तृण्मूत्रामयवातजित् अञ्जनं फलिनीमांसी पद्मोत्पलरसाञ्जनम् शैलामधुकनागाह्वं विषान्तर्दाहपित्तनुत् पटोलकटुरोहिणी चन्दनं मधुस्रवगुडूचिपाठान्वितम् निहन्ति कफपित्तकुष्ठज्वरान् विषं वमिमरोचकं कामलाम् गुडूची पद्मकारिष्टधानकारक्तचन्दनम् पित्तश्लेष्मज्वरच्छर्दिदाहतृष्णाघ्नमग्निकृत् आरग्वधेन्द्रयवपाटलिकाकतिक्तानिम्बामृता मधुरसाश्रुववृक्षपाठाः भूनिम्बसैर्यक्रपतोलकरञ्जयुग्मसप्तच्छदाग्निसुषवीफलबाणघोण्टाः आरग्वधादिर्जयति छर्दिकुष्ठविषज्वरान् कफं कण्डूं प्रमेहं च दुष्टव्रणविशोधनः असनतिनिशभूर्जश्वेतवाहप्रकीर्याः खदिरकदरभण्डी शिंशिपामेषशृङ्ग्यः त्रिहिमतलपलाशा जोङ्गकशाकशालौ क्रमुकधवकलिङ्गच्छापकर्णाश्वकर्णाः असनादिर्विजयते श्वित्रकुष्ठकफक्रिमीन् पाण्डुरोगं प्रमेहं च मेदो दोषनिबर्हणः वरुणशैर्यकयुग्मशतावरीदहनमोरबिल्वविषाणिकाः द्विबृहती द्विकरञ्जजयाद्वयं बहलपल्लवदर्भरुजाकराः वरुणादिः कफं मेदो मन्दाग्नित्वन्नियच्छति आढ्यवातं शिरःशूलङ्गुल्मञ्चान्तः सविद्रधिम् उषकस्तुत्थकं हिङ्गुकासीसद्वयसैन्धवम् सशिलाजतुकृच्छ्राश्मगुल्ममेदः कफापहम् वेल्लन्तरारणिकबूकवृषाश्मभेदगोकण्टकेत्कटसहाचरबाणकाशाः वृक्षादनीनलकुशद्वयगुण्ठगुन्द्राभल्लूकमोरटकुरण्टकरम्भपार्थाः वर्गो वीरतराद्योऽयं हन्ति वातकृतान् गदान् अश्मरीशर्करामूत्रकृच्छ्राघातरुजाहरः रोध्रशाबरकरोध्रपलाशा जिङ्गिणी सरलकट्फलयुक्ताः
कुत्सिताम्बकदलीगतशोकाः शैलवालुपरिपेलवमोचाः एष रौद्रादिको नाम मेदः कफहरो गणः योनिदोषहरस्तम्भीवर्ण्यो विषविनाशनः अर्कालर्कौ नागदन्ती विशल्या भार्ङ्गीरास्ना वृश्चिकाली प्रकीर्या प्रत्यक्पुष्पी पीततैलोदकीर्या श्वेता युग्मन्तापसानाञ्च वृक्षः अयमर्कादिको वर्गः कफमेदो विषापहः कृमिकुष्ठप्रशमनो विशेषाद्व्रणशोधनः सुरसयुगफणिज्यं कालमालाविडङ्गं खरबुसवृषकर्णीकट्फलङ्कासमर्दः क्षवकसरसिभाङ्गीकार्मुकाः काकमाची कुलहलविषमुष्टिभूस्तृणो भूतकेशी सुरसादिर्गणः श्लेष्ममेधः कृमिनिषूदनः प्रतिश्याया रुचिश्वासकासघ्नो व्रणशोधनः मुष्ककस्नुग्वराद्वीपिपलाशधवशिंशिपाः गुल्ममेहाश्मरीपाण्डुमेदोर्षः कफशुक्रजित् वत्सकमूर्वा भार्गीकटुकामरीचं घुणप्रिया च गण्डीरम् एलापाठाजाजीकट्वङ्गफलाजमोदसिद्धार्थवचाः जीरकहिङ्गुविडङ्गं पशुगन्धा पञ्चकोलकं हन्ति चलकफमेदः पीनसगुल्मज्वरशूलदुर्नाम्नः वचा जलददेवाह्वनागरातिविषाभयाः हरिद्राद्वययष्ट्याह्वकलशीकुटजोद्भवाः वचा हरिद्रादिगणा वामातीसारनाशनौ मेदः कफाढ्यपवनस्तन्यदोषनिबर्हणौ प्रियङ्गुपुष्पाञ्जनयुग्मपद्माः पद्माद्रजो योजनवल्यनन्ता मानद्रुमो मोचरसः समङ्गा पुन्नागशीतं मदनीयहेतुः अम्बष्ठा मधुकन्नमस्करी नन्दीवृक्षपलाशकच्छुराः रोध्रन्धातकिबिल्वपेशिके कट्वङ्गः कमलोद्भवं रजः गणयड्ग्वम्बष्ठादीपक्वातीसारनाशनौ सन्धानीयौ हितौ पित्ते व्रणानामपि रोपणौ मुस्तावचाग्निद्विनिषाद्वितिक्ता भल्लातपाठात्रिफला विषाख्याः कुष्ठं त्रुटी हैमवती च योनिस्तन्यामयघ्नामलपाचनाश्च न्यग्रोधपिप्पलसदा फलरोध्रयुग्मं जम्बूद्वयार्जुनकपीतनसोमवल्काः प्लक्षाम्रवञ्जुलपियालपलाशनन्दीकोलीकदम्बविरला मधुकं मधूकम् न्यग्रोधादिर्गणो वृण्यः सङ्ग्राही भग्नसाधनः मेदः पित्तास्रतृद्दाहयोनिरोगनिबर्हणः एलायुग्मतुरुष्ककुष्ठफलिनीमांसी जलध्यामकम् पृक्काचोरकचोचपत्रतगरस्थौणे यजातीरसाः शुक्तिर्व्याघ्रनखोमराह्वमगुरुः श्रीवासकः कुङ्कुमम् चण्डागुग्गुलुदेवधूपखपुराः पुन्नागनागाह्वयम् एलादिको वातकफौ विषञ्च विनियच्छति वर्णप्रसादनः कण्डूपिटिकाकोठनाशनः श्यामादन्ती द्रवन्ती क्रमुककुटरणाशङ्खिनी चर्मसाह्वा स्वर्णक्षीरीगवाक्षी शिखरिरजनकच्छिन्नरोहाकरञ्जाः बस्तान्त्रीव्याधिघातो बहलबहुरसस्तीक्ष्णवृक्षात् फलानि श्यामाद्यो हन्ति गुल्मं विषमरुचिकफौ रुद्रुजं मूत्रकृच्छ्रम् त्रयस्त्रिंशदिति प्रोक्ता वर्गास्तेषु त्वलाभतः युञ्जात्तद्विधमन्यच्चद्व्यञ्जह्यादयौगिकम् एते वर्गा दोषदूष्याद्यपेक्षकल्कक्काथस्नेहलेहादियुक्ताः पानेन स्येन्वासनेऽन्तर्बहिर्वालेपाभ्यङ्गैर्घन्ति रोगान् सुकृच्छ्रान् इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने शोधनादिगणसङ्ग्रहो नाम 15.